चतुर्थं वीर विघ्नकं प्रथमं बाल विघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्त विघ्नेशं चतुर्थं वीर विघ्नकं। शिष्टनायकम् पञ्चमं शक्ति विघ्नेशं षष्ठं ध्वज गणाधिपं सप्तमं पिंगलं देवं तथा चोच्चिष्टनायकम्। एकादशं तु हेरम्भं द्वादशं लक्ष्मीनायकं नवमं विघ्नराजेन्द्रं दशमं शिप्रधायकं एकादशं तु हेरम्भं द्वादशं लक्ष्मीनायकं। महासंज्ञं भुवनेशं चतुर्दशं नृत्ताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपं त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताख्यं पञ्चदशं षोडशोर्ध्वगणाधिपं। मोक्षार्थं नराणां येन विद्यते स्तोत्रं तु विघ्नराजस्य खद्यते षोडशात्मकं धर्मार्थकाममोक्षार्थं नराणां येन विद्यते। द्वितीयं तरुणं
द्वेषम् चतुर्थम् वीर विघ्नकम् प्रथमम् बाल विघ्नेशम् द्वितीयम् तरुणम् तथा तृतीयम् भक्त विघ्नेशम् चतुर्थम् वीर विघ्नकम् शिष्टनायकम् पञ्चमं शक्ति विघ्नेशम् षष्ठं ध्वज गणाधिपम् सप्तमं पिंगलं देवं तथा चोच्चिष्टनायकम् एकादशं तु हेरम्भं द्वादशं लक्ष्मीनायकम् नवमं विघ्नराजेन्द्रं दशमं शिप्रधायकम् एकादशं तु हेरम्भं द्वादशं लक्ष्मीनायकम् महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पञ्चदशं षोडशोर्ध्वगणाधिपं त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पञ्चदशं षोडशोर्ध्वगणाधिपम् मोक्षार्थं नराणां येन विद्यते स्तोत्रं तु विघ्नराजस्य खद्यते षोडशात्मकं धर्मार्थकाम मोक्षार्थं नराणां येन विद्यते द्वितीयम्
विघ्नेशं चतुर्थं वीर विघ्नकं प्रथमं बाल विघ्नेशं द्वितीयं तरुणं तथा तृतीयं भक्त विघ्नेशं चतुर्थं वीर विघ्नकं पिंगलं देवं तथा चोशिष्टनायकं पंचमं शक्ति विघ्नेशं षष्ठं ध्वज गणाधिपं सप्तमं पिंगलं देवं तथा चोशिष्टनायकं एकादशं तु हेरंभं द्वादशं लक्ष्मीनायकं नवमं विघ्नराजेन्द्रं दशमं शिप्रधायकं एकादशं तु हेरंभं द्वादशं लक्ष्मीनायकं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पंचदशं षोडशोर्ध्वगणाधिपं त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पंचदशं षोडशोर्ध्वगणाधिपं मोक्षार्थं नराणां येन विद्यते स्तोत्रं तु विघ्नराजस्य गद्यते षोडशात्मकं धर्मार्थकाममोक्षार्थं नराणां येन विद्यते
दशम चतुर्थम वीर विघ्नकम प्रथमं बाल विघ्नेशम द्वितीयं तरुणं तथा तृतीयं भक्त विघ्नेशम चतुर्थम वीर विघ्नकम। शिष्टनायकम् पञ्चमं शक्ति विघ्नेशं षष्ठं ध्वज गणाधिपं सप्तमं पिंगलं देवं तथा चोच्चिष्टनायकम्। एकादशं तु हेरम्भं द्वादशं लक्ष्मीनायकं नवमं विघ्नराजेन्द्रं दशमं शिप्रधायकं एकादशं तु हेरम्भं द्वादशं लक्ष्मीनायकम्। महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पञ्चदशं षोडशोर्ध्वगणाधिपं त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पञ्चदशं षोडशोर्ध्वगणाधिपं। मोक्षार्थं नराणां येन विद्यते स्तोत्रं तु विघ्नराजस्य खद्यते षोडशात्मकं धर्मार्थकाममोक्षार्थं नराणां येन विद्यते। द्वितीयं
शेषम् चतुर्थम् वीर विघ्नकम् प्रथमम् बाल विघ्नेशम् द्वितीयम् तरुणम् तथा तृतीयम् भक्त विघ्नेशम् चतुर्थम् वीर विघ्नकम् पिंगलं देवं तथा चोशिष्टनायकं पंचमं शक्ति विघ्नेशं षष्ठं ध्वज गणाधिपं सप्तमं पिंगलं देवं तथा चोशिष्टनायकं एकादशं तु हेरंभं द्वादशं लक्ष्मीनायकं नवमं विघ्नराजेन्द्रं दशमं शिप्रधायकं एकादशं तु हेरंभं द्वादशं लक्ष्मीनायकं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पंचदशं षोडशोर्ध्वगणाधिपं त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पंचदशं षोडशोर्ध्वगणाधिपं मोक्षार्थं नराणां येन विद्यते स्तोत्रं तु विघ्नराजस्य खद्यते षोडशात्मकं धर्मार्थकाममोक्षार्थं नराणां येन विद्यते द्वितीयम्
शेषम् चतुर्थम् वीर विघ्नकम् प्रथमम् बाल विघ्नेशम् द्वितीयम् तरुणम् तथा तृतीयम् भक्त विघ्नेशम् चतुर्थम् वीर विघ्नकम् पिंगलं देवं तथा चोशिष्टनायकं पंचमं शक्ति विघ्नेशं षष्ठं ध्वज गणाधिपं सप्तमं पिंगलं देवं तथा चोशिष्टनायकं तु हेरम्भम् द्वादशम् लक्ष्मीनायकम् नवमम् विघ्नराजेन्द्रम् दशमम् क्षिप्रधायकम् एकादशम् तु हेरम्भम् द्वादशम् लक्ष्मीनायकम् महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पञ्चदशं षोडशोर्ध्वगणाधिपं त्रयोदशं महासंज्ञं भुवनेशं चतुर्दशं नृत्ताक्यं पञ्चदशं षोडशोर्ध्वगणाधिपं नराणां येन विद्यते स्तोत्रं तु विघ्नराजस्य गद्यते षोडशात्मकं धर्मार्थकाममोक्षार्थं नराणां येन विद्यते